ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये 71तमं दशकं केशिवधः व्योमासुरवधः वर्णनम्। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः। गन्धर्वतामेष गतोऽपि रूक्षैः नादैः समुद्वेजितसर्वलोकः। भवद्विलोकावधिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वां तार्क्ष्यार्पिताङ्घ्रेस्तव तार्क्ष्येष चिक्षेपवक्षो भुवि नाम पादं। भृगोः पदाघात कथां निशम्य स्वेनापि शक्यं तदितीव मोहात्। प्रवञ्चयन्नस्य खुराञ्चलं द्राक् अमुञ्च चिक्षेपितदूरदूरं। सम्मूर्च्छितोऽपि द्युतिमूर्च्छितेन क्रोधोष्मणा खादितुमादृतस्त्वाम्। त्वं वाहदण्डे कृतधीश्च बाहदण्डं न्यधास्तस्य मुखे तदानीं। तद्वृद्धिरुद्धश्वसनो गतासुः सप्तीभवन् अप्ययमैक्यमागात्। आलम्भमात्रेण पशोः सुराणां प्रसादके नूत्नैवाश्वमेधे। कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयं। कंसाय ते शौरिसुतत्वमुक्त्वा तं तत्त्वधोक्तं प्रतिरुध्य वाचा। प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वम् अभिष्टुतो भूः। कदापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिदो व्योमचरोपरोधी। स चोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वा विदधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत्। एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलां व्रजस्य पदे पदे नूतनयन्नसीमं परात्मरूपिन् पवनेश पायाः। ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये 71तमं दशकं समाप्तम्।